सभा च मासमितिश्चावताम् प्रजापतैर्दुहितरौ संविदाने येना संगच्छा उपमास शिक्षाच्चारु वदानि पितरः संगतेषु विद्मते सभे नाम नलिष्टा नाम वा असि ये ते के च सभासदस्ते मे सन्तु सवाचसः एषामहं समासीननां वर्चो विज्ञानमाददे अस्याः सर्वस्याः संसदो भामीन्द्रभगिनं कृणु यद्वो मनः परागतं यद्बद्धमिह मेहवा तद्व आवर्तयामसि मयि वो रमतां मनः एषामहं समासीननां वर्चो विज्ञानमाददे